खड्गम् चक्रगदेषु चापरिघान् शूलम् भूसुण्ठिम् शिरः शङ्खम् सन्ददधिम् कुरैस्तृनयनम् सर्वाङ्गभूषावृताम् यामस्तौ स्वपिते हरौ कमलजोहन्तुम् मधुम् कैडभम् नीलाश्मद्युतिमास्य पाददशकाम् सेवे महाकाळिका सद्यश्चिन्न कृपाणमभयम् हस्तेर्वरम् बिभ्रदिम् घोरास्याम् शिरसाम् स्रजा सुरामुन्मुक्त केशालिम् सृत्या सृक्प्रवहाम् श्मशाननिलयाम् श्रुत्योशवालम् कृतिम् श्यामाङ्गी कृतमेखला सवकरैर्देवीं भजे कालिका रक्ताङ्गीं रक्तवस्त्रां करिवरविलसत्कुण्डलां चण्डदंष्ट्रां कुण्डलां चण्ड घोराम् घो करकलितकपालासि रौद्राम् त्रिनेत्राम् शत्रूणाम् प्राणहन्त्रिम् शिशु शशिमकुडाम् भावयेद्